श्रीपादुकासहस्रं प्रकीर्णपद्धतिः श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। विधौ प्रवृत्ते यद्द्रव्यं गुणसंस्कारनामभिः श्रेयः साधनमां नाथं तत्पदत्रं तथास्तु मे मधुरस्मितरम्य मौक्तिकश्रीः विशसि व्यञ्जित मञ्जुळप्राणादा सहरङ्गनृपेण वासगेहं तनुमध्या मणिपादुके त्वमेका शुभशब्द विशेषसंश्रिताभिः भवती शौरिपदावनी क्रियाभिः अनुतिष्ठति नूनमाश्रितानाम् अखिलोपद्रव शान्तिकं नवीनं मणिभिः मधुवैरिपादरक्षे भवती विक्रमणे प्रवर्धमाना युगपद्भवताम् युगान्तकाले दिवि लक्ष्मीं विदधे दिवाकराणां मञ्जुस्वनां मणिमयूखकलापिनीं त्वां दृष्ट्वा कपर्दसविधे विनिवेश्यमानां गूढीभवन्ति गरुडध्वजपादरक्षे
गरुडध्वजपादरक्षे गरुडध्वजपादरक्षे भूत्कारवन्ती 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 पुरवैरिविभूषणानि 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 मध्ये परिस्फुरित मध्ये परिस्फुरित मध्ये परिस्फुरित निर्मलचन्द्रतारा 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 प्रान्तेषु रत्ननिकरेण प्रान्तेषु रत्ननिकरेण प्रान्तेषु रत्ननिकरेण विचित्रवर्णा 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 पुष्णासिरङ्गनृपतेः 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 मणिपादुके त्वं मणिपादुके त्वं मणिपादुके त्वं चक्षुर्वशीकरण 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 यन्त्रविशेषशङ्काम् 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 पादेन रङ्गनृपतेः पादेन रङ्गनृपतेः पादेन रङ्गनृपतेः परिभुज्यमाना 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 मुक्ताफलप्रकटित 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 श्रमवारिबिन्दुः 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 उद्घण्टका उद्घण्टका उत्कण्टका मणिमयूखशतैरुतग्रैः मणिमयूखशतैरुदग्रैः मणिमयूखशतैरुदग्रैः शीत्कारिणीव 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 चरणावनिसिञ्जितैस्त्वं चरणावनिसिञ्चितैस्त्वं चरणावनिचिञ्चितैस्त्वं दूरप्रसारितकरा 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 निनदैर्मणीनाम् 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 आयाति दैत्यरिपुरिति आयाति दैत्यरिपुरिति आयाति दैत्यरिपुरिति असकृद्ध्रुवाणा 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 दैत्येश्वरानभिमुखान् दैत्येश्वरानमभिमुखान् दैत्येश्वरानभिमुखान् जनितानुकम्पा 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 मन्ये निवारयसि मन्ये निवारयसि मन्ये निवारयसि माधवपादुके त्वं माधवपादुके त्वं माधवपादुके त्वम् अच्छेद्यरश्मिनियतक्रम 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 रत्नधुर्या रत्नदुर्या रत्नदुर्या निष्कम्पकूपरनिभम् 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 दधति प्रतीकम् दधति प्रतीकम् दधति प्रतीकम् क्रीडागधेषु मधुजित्
क्रीडागतेषु मधुजित् क्रीडागतेषु मधुजित् पदपद्मलक्ष्म्याः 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 कर्णीरतस्त्वमसि कर्णीरथस्त्वमसि कर्णीरथस्त्वमसि काञ्चनपादरक्षे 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 मञ्जुस्वना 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 मरतकोपलमेचकाङ्गी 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 शोणाश्मतुण्डरुचिरा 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 मणिपादुके त्वं मणिपादुके त्वं मणिपादुके त्वं पद्माविहाररसिकस्य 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 परस्य यूनः परस्य यूनः परस्य यूनः पर्यायतां भजसि पर्यायतां भजसि पर्यायतां भजसि पञ्जरशारिकाणां पञ्जरशारिकाणां पञ्जरशारिकाणाम् कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।